सकते हैं। Hare Krishna. We are learning Bhaja Govindam text and we have completed 23 verses. We'll start from the 24th today. All of you repeat after me. Tvai, त्वयि त्वयि mayi, मयि मयि cha anyatra च अन्यत्र अन्यत्र ekah एकः विष्णुः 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 व्यर्थं व्यर्थं व्यर्थम व्यर्थम ऊपर हो गया। यसि। क्या हो गया? प्रभु जी श्लोक ऊपर हो गया, नहीं दिख रहा है। नहीं, अभी श्लोक में नहीं, इंडिविजुअल वर्ड्स दिखाना है। She is showing individual words correctly, आपको उसे देख के बोलना है। कुप्यसि कुप्यसि यसि मय्य सहिष्णुः सहिष्णुः भव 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 समचित्तः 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 सर्वत्र सर्वत्र त्वं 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 वाञ्छसि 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 अचिराद् अचिरात् अचिराद् यदि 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 विष्णुत्वं। विष्णु विष्णुत्वं। ट्रांसलेशन पढ़ेंगे। In me, in you and in everything else, none but the same all-pervading Lord Vishnu dwells. Your anger and impatience is meaningless. If you wish to attain the Supreme Vishnu soon, be equal-minded in all circumstances. Have samabhava, equanimity always. Composed by Medhathithira, devotee of Shankaracharya. Now we will learn line by line. Tvai mai chanyatraikah. Tvai mai chanyatraiko Vishnuh. त्वयि मयि मयि चान्यत्रैको विष्णुः व्यर्थं कुप्यसि मय्य सहिष्णु। व्यर्थं कुप्यसि कुप्यसि मय्य सहिष्णुः भव समचित्त सर्वत्र त्वं भव समचित्तः सर्वत्र त्वं सर्वत्र त्वं सर्वत्र त्वं सर्वत्र त्वं 24th में हिंदी वर्जन में सर्वत्र उधर वो स्पेलिंग मिस्टेक है, वो करेक्शन करना पड़ेगा। सर्वत्र ऐसा कुछ तो भी लिखा है, वो नोट करके रखना, बाद में हिंदी में राजन गुप्ता को बताएंगे। वाञ्छस्यचिराद् यदि विष्णुत्वं वाञ्छस्यचिराद् यदि विष्णुत्वं। विष्णुत्वं। वन मोर टाइम। वाञ्छस्यचिराद् यदि विष्णुत्वं वाञ्छस्यचिराद् यदि विष्णुत्वं। दो दो लाइन। त्वयि मयि चान्यत्रैको विष्णुः व्यर्थं कुप्यसि मय्य सहिष्णुः। त्वयि मयि चान्यत्रैको विष्णुः व्यर्थं कुप्यसि मय्य सहिष्णुः। भव समचित्त सर्वत्र त्वं एक मिनट। वाञ्छस्यचिराद् यदि विष्णुत्वं भव समचित्त सर्वत्र त्वं वाञ्छस्यचिराद् यदि विष्णुत्वं। पूरा श्लोक ध्यान से सुनकर दोहराना। त्वयि मयि चान्यत्रैको विष्णुः। व्यर्थं कुप्यसि मय्य सहिष्णु भव समचित्त सर्वत्र त्वं वाञ्छस्य चिराद् यदि विष्णुत्वं। त्वयि मयि चान्यत्रैको विष्णुः व्यर्थं कुपयसि मय्य सहिष्णु भव सर्वत्वं वाञ्छस्यचिरात् यदि विष्णुत्वम्। Now let us learn part by part, four part in the tune. त्वयि मयि चान्यत्रैको विष्णुः त्वयि मयि चान्यत्रैको विष्णुः त्वयि मयि चान्यत्रैको विष्णुः त्वयि मयि चान्यत्रैको विष्णुः व्यर्थं कुप्यसि मय्य सहिष्णुः व्यर्थं कुप्यसि मय्य सहिष्णुः व्यर्थं कुप्यसि मय्य सहिष्णुः व्यर्थं कुप्यसि मय्य सहिष्णुः भवसमचित्तः सर्वत्र त्वं भवसमचित्तः सर्वत्र त्वं वाञ्छस्य चिराद्यदि विष्णु त्वं वाञ्छस्य चिराद्यदि विष्णु त्वं 2 line. त्वयि मयि चान्यत्रैको विष्णुः व्यर्थं कुप्यसि मय्य सहिष्णुः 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 भवसमचित्त सर्वत्र त्वं वाञ्छस्य चिराद्यदि विष्णुत्वं भवसमचित्त सर्वत्र त्वं वाञ्छस्य चिराद्यदि विष्णुत्वं पूरा श्लोक। त्वयि मयि चान्यत्रैको विष्णुः व्यर्थं कुप्यसि मय्य सहिष्णुः भवसमचित्त सर्वत्र त्वं वाञ्छस्य चिराद्यदि विष्णुत्वं त्वयि मयि चान्यत्रैको विष्णुः कुप्यसि मय्य सहिष्णुः भवसमचित्त सर्वत्र वाञ्छस्य चिराद्यदि विष्णुत्वम्। One more time. त्वयि मयि चान्यत्रैको विष्णुः व्यर्थं कुप्यसि मय्य सहिष्णुः भवसमचित्त सर्वत्र त्वं वाञ्छस्य चिराद्यदि विष्णुत्वं त्वयि मयि चान्यत्रैको विष्णुः व्यर्थं कुप्यसि मय्य भज गोविन्दं भज गोविन्दं। भज गोविन्दं भज गोविन्दं। गोविन्दं भज मूढमते। गोविन्दं भज मूढमते। Verse number 25. Shatrau शत्रौ मित्रे मित्रे पुत्रे पुत्रे बन्धौ बन्धौ मा कुरु मा कुरु यत्नं यत्नं विग्रह विग्रह सन्धौ सन्धौ सर्वस्मिन् अपि सर्वस्मिन् अपि सर्वस्मिन् अपि। Can break it or combine, you can say sarvasminnapi. Sarvasminnapi. Pashyatmanam. Pashyatmanam. Sarvatrotsruja. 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 Vedajnanam. Vedajnanam. Let us see the translation. Do not waste your efforts to win the love of or to fight against friend and foe, children and relatives. See the true self in everyone and give up all feelings of duality completely. Stanza composed by Vedadhi Thera. Let us learn this in the tune. Shatrau mitre putre bandhau. Prabhuji, word by word. Shatrau mitre putre bandhau. Rose Prabhuji. Acha, I am sorry. Shatrau mitre putre bandhau. Shatrau mitre putre bandhau. Ma kuru yatnam vigraha sandhau. Ma kuru yatnam vigraha sandhau. Sarvasminnapi pashyatmanam. Sarvasminnapi pashyatmanam. Sarvatrotsruja vedajnanam. Sarvatrotsruja vedajnanam. 2 part. Shatrau mitre putre bandhau ma kuru yatnam vigraha sandhau. Shatrau mitre putre bandhau ma kuru yatnam vigraha sandhau. Sarvasminnapi pashyatmanam sarvatrotsruja vedajnanam. Sarvasminnapi pashyatmanam sarvatrotsruja vedajnanam. Pura shlok. It is Veda, like that. You have to pronounce Veda Jnanam. It is Veda Ajnanam. So that will become Veda Jnanam. Shatrau mitre putre bandhau ma kuru yatnam vigraha sandhau. Sarvasminnapi pashyatmanam sarvatrotsruja vedajnanam. Shatrau mitre putre bandhau ma kuru yatnam vigraha sandhau. Sarvasminnapi pashyatmanam sarvatrotsruja vedajnanam. Vedajnanam. अभी ट्यून में सीखेंगे। शत्रौ मित्रे पुत्रे बंधौ। शत्रौ मित्रे पुत्रे बन्धौ। शत्रौ मित्रे पुत्रे बन्धौ। शत्रौ मित्रे पुत्रे बन्धौ। मा कुरु यत्नं विग्रहसन्धौ। मा कुरु यत्नं विग्रहसन्धौ। मा कुरु यत्नं विग्रहसन्धौ। मा कुरु कुरु यत्नं विग्रहसन्धौ। सर्वस्मिन्नपि पश्यात्मानं। सर्वस्मिन्नपि पश्यात्मानं। सर्वस्मिन्नपि पश्यात्मानं। सर्वत्रोत्सृज भेदाज्ञानं। सर्वत्रोत्सृज भेदाज्ञानं। सर्वत्रोत्सृज भेदाज्ञानं। सर्वत्रोत्सृज भेदाज्ञानं। Line by line. शत्रौ मित्रे पुत्रे बन्धौ मा कुरु यत्नं विग्रहसन्धौ। शत्रौ मित्रे पुत्रे बन्धौ मा कुरु विग्रहसन्धौ। शत्रौ मित्रे पुत्रे बन्धौ मा कुरु यत्नं विग्रहसन्धौ। शत्रौ मित्रे पुत्रे बन्धौ मा कुरु विग्रहसन्धौ। सर्वस्मिन्नपि पश्यात्मानं सर्वत्रोत्सृज भेदाज्ञानं। सर्वस्मिन्नपि पश्यात्मानं सर्वत्रोत्सृज भेदाज्ञानं। सर्वस्मिन्नपि पश्यात्मानं सर्वत्रोत्सृज भेदाज्ञानं। सर्वस्मिन्नपि पश्यात्मानं सर्वत्रोत्सृज भेदाज्ञानं। पुरश्लो। शत्रौ मित्रे पुत्रे बन्धौ मा कुरु यत्नं विग्रहसन्धौ। सर्वस्मिन्नपि पश्यात्मानं सर्वत्रोत्सृज भेदाज्ञानं। शत्रौ मित्रे पुत्रे बन्धौ मा कुरु विग्रहसन्धौ। सर्वस्मिन्नपि पश्यात्मानं सर्वत्रोत्सृज भेदाज्ञानं। One more time. शत्रौ मित्रे पुत्रे बन्धौ मा कुरु यत्नं विग्रहसन्धौ। सर्वस्मिन्नपि पश्यात्मानं सर्वत्रोत्सृज भेदाज्ञानं। शत्रौ मित्रे पुत्रे बन्धौ मा यत्नं निग्रहसन्धौ। सर्वस्मिन्नपि पश्यात्मानं सर्वत्रोत्सृज भेदाज्ञानं। भज गोविन्दं भज गोविन्दं। भज गोविन्दं भज गोविन्दं। गोविन्दं भज मूढमते। गोविन्दं भज मूढमते। Next verse. कामं कामं क्रोधं क्रोधं लोभं लोभं मोहं मोहं त्यक्त्वा त्यक्त्वा आत्मानं आत्मानं भावय भावय। Koham. Koham. Atmajnana. Atmajnana. Vihina. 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 Mudaha. Mudaha. Te. Te. Pachyante. Pashyante. It is pachyante. Pashyante. Pashyante means something else. Pashya means to see. Either pachyante, so it is tormented is the meaning. So don't say pashyante. Pachyante. Pashyante. Naraka. Naraka. Nigudaha. Nigudaha. Let us see the translation. Giving up lust, anger, greed, and infatuation. Try to know the true self and consider, who am I? Those fools covered by ignorance. इसमें ब्रेड भी पड़ी है अगर चाहिए तो स्नेहा, 2 पीस इसमें पड़े होंगे, डिब्बा पड़ा है ना लाल लंच बॉक्स वाला बाहर, तुमने जहाँ बटर रखा है उसके पास ही। सुषमा माता जी हरे कृष्णा, रिकॉर्डिंग हो रहा है। सॉरी। Rereading the translation. Give up lust, anger, greed, infatuation. Try to know the true self and consider, who am I? Those fools covered by ignorance who lack self-knowledge, Atma-Jnana, are tormented in hells. So, Bharati Vamsa has composed this, another devotee of Shankaracharya. Kamam, Krodham, Lobham, Moham. Kamam, Krodham, Lobham, Moham. Tyaktvatmanam Bhavaya Koham. Tyaktvatmanam Bhavaya Koham. Tyaktvatmanam Bhavaya Koham. Tyaktvatmanam Bhavaya Koham. Atmajnana vihina mudaha. Atmajnana vihina mudaha. Te pachyante naraka nigudaha. Te pachyante naraka nigudaha. दो पार। कामं क्रोधं लोभं मोहं त्यक्त्वात्मानं भावय कोहम्। कामं क्रोधं लोभं भावय कोहम्। आत्मज्ञानविहीना मूढाः ते पच्यन्ते नरकनिगूढाः। आत्मज्ञानविहीना ते पच्यन्ते नरकनिगूढाः। पूरा श्लोक। कामं क्रोधं लोभं मोहं त्यक्त्वात्मानं भावय कोहम्। आत्मज्ञानविहीना मूढाः ते पच्यन्ते नरकनिगूढाः। कामं क्रोधं लोभं मोहं त्यक्त्वात्मानं भावय ते पच्यन्ते नरकनिगूढाः। Let us learn in the tune part by part. कामं क्रोधं लोभं मोहं। कामं क्रोधं लोभं मोहं। कामं क्रोधं लोभं मोहं। कामं क्रोधं लोभं मोहं। त्यक्त्वात्मानं त्वात्मानं भावय कोऽहम्। त्यक्त्वात्मानं भावय कोऽहम्। आत्मज्ञानविहीना मूढा। मूढ़ा है और निगूढ़ा भी है, लेकिन ट्यून में आने के लिए that ha is suppressed. Okay, since we are singing not ऐसे श्लोका श्लोका रहेगा तो मूढ़ा हम बोलते थे। अभी हम we are singing like a song, so some exceptions are allowed. आत्मज्ञान विहीना मूढ़ा। पच्यन्ते नरक निगूढ़ा। ते पच्यन्ते नरक निगूढ़ा। Line by line. कामं क्रोधं लोभं मोहं त्यक्त्वात्मानं भावय कोऽहम्। कामं क्रोधं लोभं मोहं कामं क्रोधं लोभं मोहं त्यक्त्वात्मानं भावय कोऽहम्। आत्मज्ञानविहीना मूढा ते पच्यन्ते नरकनिगूढा। आत्मज्ञानविहीना मूढा पच्यन्ते आत्मज्ञानविहीना मूढा ते पच्यन्ते नरकनिगूढा। पूरा श्लोक। कामं क्रोधं लोभं मोहं त्यक्त्वात्मानं भावय कोऽहम्। आत्मज्ञानविहीना मूढा ते पच्यन्ते नरकनिगूढा। कामं क्रोधं लोभं मोहं One more time. कामं क्रोधं लोभं मोहं त्यक्त्वात्मानं भावय कोऽहम्। आत्मज्ञानविहीना मूढा ते पच्यन्ते नरकनिगूढा। कामं क्रोधं लोभं मोहं त्यक्त्वात्मानं भावय आत्मज्ञानविहीना भज गोविन्दं भज गोविन्दं भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते। गोविन्दं भज मूढमते। आज सीखा हुआ तीनों श्लोक एक बार रिवाइज करेंगे। All of you just listen. त्वयि मयि चान्यत्रैको विष्णुः व्यर्थं कुप्यसि मय्यसहिष्णुः। भव समचित्त सर्वत्र त्वं पाञ्चस्य चिराद्यदि विष्णुत्वं भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते। शत्रौ मित्रे पुत्रे बन्धौ मा कुरु यत्नं विग्रहसन्धौ सर्वस्मिन्नपि पश्यात्मानं सर्वत्रोत्सृज भेदाज्ञानं भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते। कामं क्रोधं लोभं मोहं त्यक्त्वात्मानं भावय कोऽहम् आत्मज्ञान विहीना मूढा ते पच्यन्ते नरकनिगूढा। भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते। All of you repeat after me. Hare Krishna, Hare Krishna, Hare Krishna, Hare Krishna, Hare Hare Krishna, Krishna Krishna, Hare Hare, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Hare Rama, Hare Rama, Rama Rama, Hare Hare, Rama.